श्रीमन्नारायणीयम् अथ चतुष्षष्टितमं दशकं गोविन्दाभिषेकम् तथा गोपालक आलोक्यशैलो आलोक्यशैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोका विश्वेश्वरं त्वामभिमध्य विश्वे नन्दम् भव जातकमन्वपृच्छन् गर्गोदितो निर्गदितो निजाय वर्गाय तातेन तव प्रभावः पूर्वाधिकस्त्वयि अनुराग एषान् बहुमानभारः ततोवमानोदिततत्त्वबोधः सुराधिराजः सह दिव्यगव्या उपेत्यतुष्टावस नष्टगर्वः स्पृष्ट्वा पदाचुम् मणिमौलिनाथे स्नेह स्नुतैस्त्वां सुरभिमयोभिर्गोविन्दनामाङ्कितमभ्यषिञ्चत् ऐरावतोपाहृतदेव्य गङ्गा पाथोभिरिन्द्रोऽपि च जातहर्षः नारायणाखिलगुरो भगवन्नमस्ते जगत्रयेशे त्वयि गोकुलेशे तथापि शिक्ते सति गोपवाटः न केऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन्ति तावारुणपूरुषेण नीतस्तमानेतुमगापुरीन् त्वं तां वारुणी कारणमत्यरूपः जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्य तातम् उपागतस्तत्क्षणमात्रगेहं पिता वदत्तच्चरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकन भद्रतृष्णान् निरीक्ष्य विष्णो परमं पदं तद् दुरापमन्यैस्त्वमधितृशस्तान् स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्ना खलु गोपसङ्गा त्वयैव भूमन् पुनरुद्धृतास्ते करपधरव देवं देव कुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि परात्मा पवनपुरनिवासिं पाहि मा मामयेभ्य श्रीकृष्णशरणं मम सर्वत्र गोविन्दनामसङ्कीर्तनम् Govinda, Govinda.